हवामहे कविम् कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वनोतिभिस्सीद साधनम् ॐ श्रीमहागणाधिपतये नमः ॐ श्रीसरस्वत्यै नमः ॐ श्री वेदपुरुषाय नमः ॐ श्री दुर्गायै नमः ॐ श्री गुरुभ्यो नमः अथ देव्याः कवचम् ॐ अस्य श्रीचण्डीकवचस्य ब्रह्मा ब्रह्मा ऋषिः अनुष्टुप्ः चामुण्डादेवता अङ्गन्या सोक्तमातरो बीजं नवार्णो मन्त्रशक्तिः दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन पारायणे विनियोगः मार्कण्डेय उवाच यद्गुह्यम् परमं लोके सर्वरक्षाकरं नृणाम् यन्न कस्यचिदाख्यातम् तन्मे ब्रूहि पितामहः ब्रह्मोवाच अस्ति गुह्यतमम् विप्रसर्वभूतोपकारकम् देव्यास्तु कवचम् पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गता न तेषां जायते किञ्चिदशुभं गणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते ये स्मरन्ति देवेसि रक्षसे तान्न संशयः प्रेतसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्री गज समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी सिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वा भरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणसौभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेदकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सर्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानिथं देवानां च हिताय वै नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणेवतु वाराही नैरुत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षे दधस्ताद् वैष्णवी तथा एवं दश दिशो रक्षे चामुण्डा शववाहना जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षे दुमा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षे यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये भु, यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी सिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका मधरे चामृतकलाजित्वायां च चा सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिका चित्रघण्टा च महामाया च तालुके कामाक्षी च बुकं रक्षेद् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी स्कन्धयो खड्गिनी रक्षेद् बाहूमे वज्रधारिणी दण्डिनी रक्षे दिकाचाङ्गुलीश्वरी रक्षे रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी मनश्चोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च रक्षे गुह्यं गुह्येश्वरी तथा पूतना कामिकामेढ्रं मुदे महिषवाहिनी कट्यां भगवती रक्षे जानुनि विन्ध्यवासिनि महाबला रक्षे सर्वकामप्रदायिनि गुल्फयोर्नारसिंही च पादपृष्ठे तु तैजसी पादाङ्गुलीषु श्रीरक्षेत्पादाधस्थलवासिनी नखान्दांष्टाकराली च केशांश्च युवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा पार्वती मन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वाला मधेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेच्छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिम् रक्षेन्मे धर्मधारिणि प्राणापानौ तथा व्यानमुदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्वं रजस्तमश्चैव रक्षेन्नारायणी सदा यु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यस्य कीर्तिं च लक्ष्मीं च धनं विद्यां चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके पुत्रान् रक्षे, रक्षे महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानम् सुपथा मार्गम् क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतस्थिता रक्षाहीनं तु यस्थानम् वर्जितम् कवचेन तु तत्सर्वम् रक्ष मे देवि जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदि शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्धलाभश्च विजयः सार्वकामिकः यं यम् चिन्तयते कामं तं तं प्राप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मध्यः सङ्ग्रामेष्वपराजितः त्रैलोके तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यम् त्रिसन्ध्यम् श्रद्धयान्वितः दैवी कला भवेत्तस्य त्रैलोक्येष्वपराजितः जीवेद्वर्षशतम् साग्रमपमृत्युविवर्जितः नस्यन्ति दिव्याधयः सर्वे लोता विस्फोटकादयः स्थावरम् जङ्गमम् चैव कृत्रिमम् चापि यद्विषम् भिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः सहजा कुल शाकिनी तथा अन्तरिक्षचरा घोरा ग्रहभूतपिसाचाश्च महाबलाः यक्षगन्धर्वराक्षसाः ब्रह्म राक्षसवेतालाः कूष्माण्डाभैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तसतीं चण्डीम् कृत्वा तु कवचम् पुरा यावद्भूमण्डलं धत्ते स शैलवनकानम् तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानम् यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यम् महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते